आज दुर्गा सप्तशती के द्वितीय अध्याय को सरलता से पढ़ना सीखेंगे। द्वितीयोऽध्यायः विनियोगः। ॐ मध्यम चरित्रस्य विष्णुर्ऋषिः। ॐ मध्यम चरित्रस्य विष्णुर्ऋषिः। महालक्ष्मीर्देवता। महालक्ष्मीर्देवता। उष्णिक्छन्दः। उष्णिक्छन्दः। शाकम्भरी शक्तिः। शाकम्भरी शक्तिः। दुर्गा बीजम्। दुर्गा बीजम्। वायुस्तत्त्वम्। वायुस्तत्त्वम्। यजुर्वेदः स्वरूपम्। यजुर्वेदः स्वरूपम्। श्री महालक्ष्मी प्रीत्यर्थं। श्री महालक्ष्मी प्रीत्यर्थं। मध्यम चरित्र पाठे विनियोगः। मध्यम चरित्र पाठे विनियोगः। ध्यानम्। ध्यानम्। ॐ अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकाम्। ॐ अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकाम्। दण्डं शक्तिमसिं च चर्मजलजं घण्टासुराभाजनं। दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम्। शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननाम्। शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननाम्। सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ नमश्चण्डिकायै। ॐ नमश्चण्डिकायै। ॐ ह्रीं ऋषिरुवाच। ॐ ह्रीं ऋषिरुवाच। देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा। देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा। महिषेसुराणामधिपे देवानां च पुरन्दरे। महिषेसुराणामधिपे देवानां च पुरन्दरे। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं। जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं। पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ। पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ। यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं। यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं। त्रिदशाः कथयामासुर्देवा विभव विस्तरम्। त्रिदशाः कथयामासुर्देवा विभव विस्तरम्। सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च। सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च। अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि। स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि। विचरन्ति यथा मर्त्या महिषेण दुरात्मना। विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वः कथितं सर्वममरारिविचेष्टितम्। एतद्वः कथितं सर्वममरारिविचेष्टितम्। शरणं वः प्रपन्नाः स्मो वधस्तस्य विचिन्त्यताम्। शरणं वः प्रपन्नाः स्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः। इत्थं निशम्य देवानां वचांसि मधुसूदनः। चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ। चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ। ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः। ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः। निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च। निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य। शङ्करस्य च। अन्येषां चैव देवानां शक्रादीनां शरीरतः। अन्येषां चैव देवानां शक्रादीनां शरीरतः। निर्गतं समूहतेजस्तच्चैक्यं समगच्छत। निर्गतं समूहतेजस्तच्चैक्यं समगच्छत। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम्। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम्। ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम्। ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम्। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्। एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। यदभूच्छाम्भवं तेजस्तेनाजायत तन्मुखम्। यदभूच्छाम्भवं तेजस्तेनाजायत तन्मुखम्। याम्येन च भवन् केशा बाहवो विष्णुतेजसा। याम्येन च भवन् केशा बाहवो विष्णुतेजसा। सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत्। सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत्। वारुणेन च जङ्घोरुनितम्बस्तेजसा भुवः। वारुणेन च जङ्घोरुनितम्बस्तेजसा भुवः। ब्रह्मणस्तेजसा पादौ तदङ्गुल्यौर्कतेजसा। ब्रह्मणस्तेजसा पादौ तदङ्गुल्यौर्कतेजसा। वसूनां च कराङ्गुल्यः कौबेरेण च नासिका। वसूनां च कराङ्गुल्यः कौबेरेण च नासिका। तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा। तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा। नयनत्रितयं जज्ञे तथा पावकतेजसा। नयनत्रितयं जज्ञे तथा पावकतेजसा। भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलस्य च। भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलस्य च। अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। ततः समस्तदेवानां तेजोराशिसमुद्भवा। ततः समस्तदेवानां तेजोराशिसमुद्भवा। तां विलोक्य मुदं प्रापुरमरा महिषार्दिता। तां विलोक्य मुदं प्रापुरमरा महिषार्दिता। शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक्। शूलं शूलाद्विनिष्कृष्य ददौ तस्य पिनाकधृक्। चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः। चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः। शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः। शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः। मारुतो दत्तवांश्चापं बाणपूर्णे तथे सुधी। मारुतो दत्तवांश्चापं बाणपूर्णे तथे सुधी। वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः। वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः। ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात्। ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात्। कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ। कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ। प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम्। प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम्। समस्तरोमकूपेषु निजरश्मीन् दिवाकरः। समस्तरोमकूपेषु निजरश्मीन् दिवाकरः। कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम्। कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम्। क्षीरोदश्चामलं हारमजरे च तथाम्बरे। क्षीरोदश्चामलं हारमजरे च तथाम्बरे। चूडामणिं तथा दिव्यं कुण्डले कटकानि च। चूडामणिं तथा दिव्यं कुण्डले कटकानि च। अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु। अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु। नूपुरौ विमलौ तद्वद्ग्रेवैकमनुत्तमम्। नूपुरौ विमलौ तद्वद्ग्रेवैकमनुत्तमम्। अङ्गुलीयकरत्नानि समस्ता स्वङ्गुलीषु च। अङ्गुलीयकरत्नानि समस्ता स्वङ्गुलीषु च। विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम्। विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम्। अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम्। अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम्। अम्लानपङ्कजां मालां शिरस्युरसि चापराम्। अम्लानपङ्कजां मालां शिरस्युरसि चापराम्। अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम्। अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम्। हिमवानवाहनं सिंहं रत्नानि विविधानि च। हिमवानवाहनं सिंहं रत्नानि विविधानि च। ददावशून्यं सुरया पानपात्रं धनाधिपः। ददावशून्यं सुरया पानपात्रं धनाधिपः। शेषश्च सर्वनागेशो महामणिविभूषितम्। शेषश्च सर्वनागेशो महामणिविभूषितम्। नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम्। नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम्। अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा। अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा। सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः। सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः। तस्यानादेन घोरेण कृत्स्नमापूरितं नभः। तस्यानादेन घोरेण कृत्स्नमापूरितं नभः। अमायताति महता प्रतिशब्दो महानभूत्। अमायताति महता प्रतिशब्दो महानभूत्। चुक्षुभुः सकला लोकाः समुद्राश्च चकम्पिरे। चुक्षुभुः सकला लोकाः समुद्राश्च चकम्पिरे। चचाल वसुधा चेलुः सकलाश्च महीधरा। चचाल वसुधा चेलुः सकलाश्च महीधरा। जयेति देवाश्च मुदा तामूचुः सिंहवाहिनी। जयेति देवाश्च मुदा तामूचुः सिंहवाहिनी। तुष्टुवुर्मुनैश्चैनां भक्तिनम्रात्ममूर्तयः। तुष्टुवुर्मुनैश्चैनां भक्तिनम्रात्ममूर्तयः। दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः। दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः। सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः। सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः। आह किमेतदिति क्रोधादाभास्य महिषासुरः। आह किमेतदिति क्रोधादाभास्य महिषासुरः। अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः। अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः। स ददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा। स ददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा। पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बराम्। पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बराम्। क्षोभिताशेषपातालां धनुर्ज्ञानिः स्वनेन ताम्। क्षोभिताशेषपातालां धनुर्ज्ञानिः स्वनेन ताम्। दिशो भुजसहस्रेण समन्ताद्याप्य संस्थिताम्। दिशो भुजसहस्रेण समन्ताद्याप्य संस्थिताम्। ततः प्रववृते युद्धं तया देव्या सुरद्विषाम्। ततः प्रवृते युद्धं तया देव्या सुरद्विषाम्। शस्त्रास्त्रैर्बहुधा मुक्तैरादिपि दिगन्तरम्। शस्त्रास्त्रैर्बहुधा मुक्तैरादिपि दिगन्तरम्। महिषासुरसेनानिश्चिक्षुराख्यो महासुरः। महिषासुरसेनानिश्चिक्षुराख्यो महासुरः। युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः। युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः। रथानामयुतैः षड्भिरुदग्राख्यो महासुरः। रथानामयुतैः षड्भिरुदग्राख्यो महासुरः। अयुध्यतायुतानां च सहस्रेण महाहनुः। अयुध्यतायुतानां च सहस्रेण महाहनुः। पञ्चाशद्भिश्च नियुतैरसिलोमा महासुरः। पञ्चाशद्भिश्च नियुतैरसिलोमा महासुरः। अयुतानां शतैः षड्भिर्बास्कलो युयुधे रणे। अयुतानां शतैः षड्भिर्। शूरैर्वासकरो युधे रणे। गजवाजिसहस्रौ घैरनेकैः परिवारितः। गजवाजिसहस्रौ घैरनेकैः परिवारितः। वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत। वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत। विडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः। विडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः। युयुधे संयुगे तत्र रथानां परिवारितः। युयुधे संयुगे तत्र रथानां परिवारितः। वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत। वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत। विडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः। विडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः। युयुधे संयुगे तत्र रथानां परिवारितः। युयुधे संयुगे तत्र रथानां परिवारितः। अन्ये च तत्रायुतसो रथनागहयैर्वृताः। अन्ये च तत्रायुतसो रथनागहयैर्वृताः। युयुधुः संयुगे देव्याः सह तत्र महासुराः। युयुधुः संयुगे देव्याः सह तत्र महासुराः। कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा। कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा। हयानां च वृतो युद्धे तत्राभून्महिषासुरः। हयानां च वृतो युद्धे तत्राभून्महिषासुरः। तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा। तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा। युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः। युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः। केचिच्च चिक्षुपुः शक्तिः केचित् पाशास्तथा परे। केचिच्च चिक्षुपुः शक्तिः केचित् पाशास्तथा परे। देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः। देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः। सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका। सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका। लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी। लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी। अनायस्तानना देवी स्तूयमाना सुरर्षिभिः। अनायस्तानना देवी स्तूयमाना सुरर्षिभिः। मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी। मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी। सोऽपि क्रुद्धो धुतसटो देव्या वाहनकेसरी। सोऽपि क्रुद्धो धुतसटो देव्या वाहनकेसरी। चचारासुरसैन्येषु वने शिश्वहुतासनः। चचारासुरसैन्येषु वने शिश्वहुतासनः। निःश्वासान्मुमुचेयाश्च युध्यमाना रणेऽम्बिका। निःश्वासान्मुमुचेयाश्च युध्यमाना रणेऽम्बिका। त एव सद्यः सम्भूता गणाः शतसहस्रशः। त एव सद्यः सम्भूता गणाः शतसहस्रशः। युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः। युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः। नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिता। नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिता। अवादयन्तः पटहान् गणाः सङ्घास्तथा परे। अवादयन्तः पटहान् गणाः सङ्घास्तथा परे। मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे। मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे। ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः। ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः। खड्गादिभिश्च शतशो निजघान महासुरान्। खड्गादिभिश्च शतशो निजघान महासुरान्। पातयामास चैवान्यान् घण्टास्वनविमोहितान्। पातयामास चैवान्यान् घण्टास्वनविमोहितान्। असुरान् भुवि पाशेन बद्धा चान्यान् अकर्षयत्। असुरान् भूमि पाशेन बद्ध्वा चान्यायकर्षयत्। केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे। केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे। विपोतिथा निपातेन गदया भुवि सेरते। विपोतिथा निपातेन गदया भुवि सेरते। वेमुश्च केचिदरुधिरं मुसलेन भृशं हता। वेमुश्च केचिदरुधिरं मुसलेन भृशं हता। केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि। केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि। निरन्तराः सरौघेण कृताः केचिद्रणाजिरे। निरन्तराः सरौघेण कृताः केचिद्रणाजिरे। सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः। सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः। केषाञ्चिद् बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे। केषाञ्चिद् बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे। शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः। शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः। विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः। विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः। एकबाहव अक्षिचरणाः केचिद्देव्या द्विधा कृताः। एकबाहव अक्षिचरणाः केचिद्देव्या द्विधा कृताः। छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः। छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः। कबन्धा युयुधुर्देव्या गृहीत परमायुधाः। कबन्धा युयुधुर्देव्या गृहीत परमायुधाः। ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः। ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः। कबन्धाश्छिन्न शिरसः खड्गशक्त्र्यष्टिपाणयः। तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः। तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः। पातितैरथ नागास्वैरसुरैश्च वसुन्धरा। पातितैरथ नागास्वैरसुरैश्च वसुन्धरा। अगम्या सा भवत्तत्र यत्राभूत्स महारणः। अगम्या सा भवत्तत्र यत्राभूत्स महारणः। शोणितौघा महानद्यः सद्यस्तत्र प्रसुस्रुवुः। शोणितौघा महानद्यः सद्यस्तत्र प्रसुस्रुवुः। मध्ये चासुरसैन्यस्य वारणासुरवाजिनां। मध्ये चासुरसैन्यस्य वारणासुरवाजिनां। क्षणेन तन्महासैन्यमसुराणां तथाम्बिका। क्षणेन तन्महासैन्यमसुराणां तथाम्बिका। निन्ये क्षयं तथा वह्निस्तृणदारुमहाचयम्। निन्ये क्षयं तथा वह्निस्तृणदारुमहाचयम्। स च सिंहो महानादमुत्सृजन्धुतकेसरः। स च सिंहो महानादमुत्सृजन्धुतकेसरः। शरीरेभ्यो मरारीणामसूनिव विचिन्वति। शरीरेभ्यो मरारीणामसूनिव विचिन्वति। देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः। देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः। यथैषां तुतुसुर्देवाः पुष्पवृष्टिमुचो दिवि। यथैषां तुतुसुर्देवाः पुष्पवृष्टिमुचो दिवि। ॐ श्री मार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। इसी प्रकार दुर्गा सप्तशती सरलता से पढ़ने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। जय माँ दुर्गे।